ॐ अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्या धरपन्नगाश्च पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरुपत्तनाति पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मांशगुडन्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी एकस्त्रिधा ऋग्यजुः साममूर्ति तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेश्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोणस्थः पिङ्गलो बभ्रुः कृष्णारौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थापयः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति इति श्रीदशरथप्रोक्तं शनैश्चरस्तोत्रं सम्पूर्णम्।